श्रीगुरुभ्यो नमः। हरि ओम्। श्रीनरसिंहनखस्तुतिः। पान्त्वस्मान् पुरुहूतवैरिबलवन् मातङ्गमाद्यद्घटा कुम्भोच्छाद्रिविपाटनाधिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरादारिता रातिदूर प्रध्वस्तध्वान्तशान्ता प्रविततमनसा भाविता भूरिभागैः। लक्ष्मीकान्तसमन्ततोऽपि कलयन् नैवेशितुस्ते समं पश्याम्युत्तमवस्तु दूरतरतोऽस्पास्तं रसो योष्ठमः। यद्रोषोत्करदक्षनेत्रकुटिल प्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेशशक्रोत्कराः। इति श्रीमध्वाचार्यविरचित श्रीनरसिंहनखस्तुतिः।